ओम श्री ऋणमोचन महागणपति स्तोत्रम। अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः। श्री ऋणमोचक महागणपतिर्देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगम रक्तवस्त्रम सितकुसुमगण है पूजितम रक्तगंध है। श्रीराब्धो रत्नपीठे सुरतरुविमले रत्न सिंहासनस्तम। दूर्भिः पाशांकुश श्रेष्ठाभयधर्मतुलम चंद्रमौलिम त्रिनेत्रम। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं। महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं। सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं। सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत ऋणमुक्तो धनी भवेत्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं। महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं। सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं। सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत ऋणमुक्तो धनी भवेत्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं। महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं। सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं।
पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेत् नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये
धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये
पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरधरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत ऋणमुक्तो धनी भवेत् इति श्री ब्रह्माण्डपुराणे श्री ऋणमोचन महागणपति स्तोत्रम् श्री गणेशार्पणमस्तु। ओम गं गणपते